अथाष्टात्रिंशः सर्गः। ताम् कथाम् कौशिको रामे निवेद्य मधुराक्षराम् पुनरेवापरम् वाक्यम् काकुत्स्थमिदमब्रवीत्। अयोध्याधिपतिर्वीरपूर्वमासीन्नराधिपः सगरो नाम धर्मात्मा प्रजाकामः स चाप्रजः। वैदर्भदुहिता रामकेशिनी नाम नामतः ज्येष्ठा सगरपत्नी सा धर्मिष्ठा सत्यवादिनी। अरिष्टनेमेर्दुहिता सुपर्णभगिनी तु सा द्वितीया सगरस्यासीत् पत्नी सुमतिसंज्ञिता। ताभ्याम् सह महाराजः पत्नीभ्याम् तप्तवांस्तपः हिमवन्तम् समासाद्य भृगुः प्रस्रवणे गिरौ। अथ वर्षशते पूर्णे तपसाराधितो मुनिः सगराय वरम् प्रादाद्भृगुः सत्यवताम् वरः। अपत्यलाभः सुमहान् भविष्यति तवानघा कीर्तिम् चाप्रतिमाम् लोके प्राप्स्यसे पुरुषर्षभा। एका जनयिता तातपुत्रम् वंशकरम् तव 6 पुत्रसहस्राणि अपरा जनयिष्यति। भाषमाणम् महात्मानम् राजपुत्र्यौ प्रसाद्यतम् ऊचतुः परमप्रीते कृताञ्जलिपुटे तदा। एकः कस्याः सुतो ब्रह्मन् का बहून् जनयिष्यति श्रोतुमिच्छामहे ब्रह्मन् सत्यमस्तु वचस्तव। तयोस्तद्वचनम् श्रुत्वा भृगुः परमधार्मिकः उवाच परमाम् वाणीम् स्वच्छन्दोऽत्र विधीयता। एको वंशकरो वास्तु बहवो वा महाबलाः कीर्तिमन्तो महोत्साहाः का वा कम्बरमिच्छति। मुनेस्तु वचनम् श्रुत्वा केशिनी रघुनन्दना पुत्रम् वंशकरम् राम जग्राह नृपसन्निधौ। 6 पुत्रसहस्राणि सुपर्णभगिनी तदा महोत्साहान् कीर्तिमतो जग्राह सुमतिः सुतान्। प्रदक्षिणमृषिम् कृत्वा शिरसाभिप्रणम्यतम् जगामस्वपुरम् राजा सभार्यो रघुनन्दना। अथ काले गते तस्य ज्येष्ठा पुत्रम् व्यजायत असमञ्ज इति ख्यातम् केशिनी सगरात्मजम्। सुमतिस्तु नरव्याघ्रगर्भतुम्बम् व्यजायत 6 पुत्रसहस्राणि तुम्बभेदाद्विनिःसृताः। घृतपूर्णेषु कुम्भेषु धात्र्यस्तान् समवर्धयन् कालेन महता सर्वे यौवनम् प्रतिपेदिरे। अथ दीर्घेण कालेन रूपयौवनशालिनः 6 पुत्रसहस्राणि सगरस्याभवंस्तदा। स च ज्येष्ठो नरश्रेष्ठ सगरस्यात्मसम्भवः। बालान् गृहीत्वा तु जले सरैवा रघुनन्दन प्रक्षिप्य प्राह सन्नित्यम् मज्जतस्तान्निरीक्ष्य वै। एवम् पापसमाचारः सज्जनप्रतिपादकः पौराणामहिते युक्तः पित्रा निर्वासितः पुरात्। तस्य पुत्रोऽंशुमान्नाम असमञ्जस्य वीर्यवान् सम्मतः सर्वलोकस्य सर्वस्यापि प्रियम् वदः। ततः कालेन महता मतिः समभिजायत सगरस्य नरश्रेष्ठ यजेयमिति निश्चिता। सकृत्वा निश्चयम् राजा सोपाध्यायगणस्तदा यज्ञकर्मणि वेदज्ञो यष्टुम् समुपचक्रमे। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 38 सर्गः।